The paths of mantra chanters and yogis differ in one way. A yogi and a mantra chanter both strive for optimal results by purifying their consciousness. We know that asanas, breathing, and meditation help the former. What about the latter? A yajna priest masters specific mantras that enable him to take his consciousness to a pristine state. The rare Valkilya mantras are an example. The Valkilya rishis, though minute in stature, were masters of manifestation. Through their tapas, they cause Indra energy to flourish in heaven and earth. Thereby, the 5 pranas arise in their pristine form. A yajna priest chants the Valkilya mantras to purify his prana energies before engaging in critical yajnas. Let us experience the Valkilya mantra for a brief moment. The chant that we will listen to now is from the TTD channel. उपधीयन्ते गच्छति गच्छत्युपधीयन्त उपधीयन्ते गच्छति स्वाराद्यग्नुस्वाराद्यं गच्छत्युपधीयन्त उपधीयन्ते गच्छति स्वाराद्यम् उपधीयन्त इत्युपाधीयन्ते गच्छति स्वाराद्यग्नुस्वाराद्यं गच्छति स्वाराद्यगो सप्त सप्त स्वाराद्यं गच्छति स्वाराद्यगो सप्त स्वाराद्यगो सप्त सप्त स्वाराद्यग्नुस्वाराद्यगो सप्त बालखिल्या सप्त स्वाराद्यग्नुस्वाराद्यगो सप्त बालखिल्या स्वाराद्यमिति स्वाराज्यम् सप्त बालखिल्या सप्त सप्त बालखिल्या पुरस्तात् बालखिल्या सप्त सप्त बालखिल्या पुरस्तात् बालखिल्या पुरस्तात् बालखिल्या पुरस्तादुपोप पुरस्तात् बालखिल्या पुरस्तादुप बालखिल्या इति बालखिल्याः पुरस्तादुपोप पुरस्तादुपदधाति पुरस्तादुपदधाति उपदधाति दधात्युपोपदधाति सप्त सप्त दधात्युपोपदधाति सप्त दधाति सप्त सप्त दधाति सप्त पश्चात् सप्त दधाति सप्त पश्चात् सप्त पश्चात् सप्त सप्त पश्चात् सप्त सप्त पश्चात् सप्त पश्चात् सप्त सप्त पश्चात् सप्त वै सप्त पश्चात् सप्त वै सप्त वै शीरुषण्या वै सप्त वै शीरुषण्या वै शीरुषण्या वै शीरुषण्या प्राणा शीरुषण्या वै शीरुषण्या प्राणा शीरुषण्या प्राणा शीरुषण्या प्राणा द्वौ प्राणा शीरुषण्या प्राणा द्वौ प्राणात्वाववाञ्चौ द्वौ प्राणात्वाववाञ्चौ प्राणा इति प्राणाः त्वाववाञ्चाववाञ्चौ द्वौ त्वाववाञ्चौ प्राणानामवाञ्चौ द्वौ त्वाववाञ्चौ प्राणानाम् अवाञ्चौ प्राणानामवाञ्चाववाञ्चौ प्राणानागो सवीर्यत्वाय प्राणानामवाञ्चाववाञ्चौ प्राणानागो सवीर्यत्वाय प्राणानागो
सवीर्यत्वाय सवीर्यत्वाय प्राणानाम् प्राणानागो सवीर्यत्वाय मूर्धा मूर्धा सवीर्यत्वाय प्राणानाम् प्राणानागो सवीर्यत्वाय मूर्धा प्राणानामिति प्राणानाम् सवीर्यत्वाय मूर्धा मूर्धा सवीर्यत्वाय सवीर्यत्वाय मूर्धास्यसि मूर्धा सवीर्यत्वाय सवीर्यत्वाय मूर्धासि सवीर्यत्वायेति सवीर्यात्वाय मूर्धास्यसि मूर्धा मूर्धादिराट्राडसि मूर्धा मूर्धादिराट् असिराट्राडस्य दिराडिति राडस्य दिराडिति राडिति राट्राडिति पुरस्तात् पुरस्तादिति राट्राडिति पुरस्तात् इति पुरस्तात् पुरस्तादिति पुरस्तादुपोप पुरस्तादिति पुरस्तादुप पुरस्तादुपोप पुरस्तात् पुरस्तादुपदधाति दधात्युपपुरस्तात् पुरस्तादुपदधाति उपदधाति दधात्युपोपदधाति यन्त्री यन्त्री दधात्युपोपदधाति यन्त्री दधाति यन्त्री यन्त्री दधाति दधाति यन्त्री राट् राट् यन्त्री दधाति दधाति यन्त्री राट् यन्त्री राट् राट् यन्त्री यन्त्री राडिति राट् यन्त्री यन्त्री राडिति राडिति राट् राडिति पश्चात् पश्चादिति राट् राडिति पश्चात् इति पश्चात् पश्चादिति पश्चात् प्राणान् प्राणान् पश्चादिति पश्चात् प्राणान् पश्चात् प्राणान् प्राणान् पश्चात् पश्चात् प्राणानेवैव प्राणान् पश्चात् पश्चात् प्राणानेव प्राणानेवैव प्राणान् प्राणानेवास्मा एव प्राणान् प्राणानेवास्मै प्राणानिति प्राणान् एवास्मा एवैवास्मै समीचः समीचोऽस्मा एवैवास्मै समीचः अस्मै समीचः समीचोऽस्मा अस्मै समीचो दधाति दधाति समीचोऽस्मा अस्मै समीचो दधाति समीचो दधाति दधाति समीचः समीचो दधाति दधातीति दधाति यो वैताम् ब्रह्मणो वेद अमृतेनामृताम् पुरीम् तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिम् प्रजाम् ददुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।